हरि ओम सर्वेभ्यः धन्यवाद समर्पणं कथमासीत् कार्यक्रमः कथमस्ति भोः अस्तु एतादृशसुन्दरकार्यक्रमस्य साफल्यार्थं ये ये सहायं कृतवन्तः तेभ्यः सर्वेभ्यः संस्कृतभारतीपरतया हार्दान् धन्यवादान् वितरामि कार्यक्रमे धनसहायं कृतद्भ्यः विश्वेश्वरय्य कोऑपरेटिव् बैंक् शङ्करपुरं श्रीचरण कोऑपरेटिव् बैंक् बसवनगुडि अमृतशिशुनिवासः बसवनगुडि इत्यादि संस्थाभ्यः अपि धन्यवादः कार्यक्रमस्य वार्तां प्रसारितवद्भ्यः वार्तापत्रिका दूरदर्शनादिमाध्यमप्रतिनिधिभ्यः अपि धन्यवादाः अनेके हितैषिणः संस्कृतप्रेमिणः पोषकाश्च कायेन वाचा मनसा धनेन च सहकृतवन्तः तेभ्यः सर्वेभ्यः अपि धन्यवादाः सांस्कृतिककार्यक्रमाणां ध्वनिसम्पादनं तन्नाम एडिटिङ्ग् कृतवत्यै शशिरेखा भगिन्यै अपि धन्यवादाः सांस्कृतिककार्यक्रमेषु भाषापरिष्कारादिद्वारा सहायम् आचरितवद्भ्यः श्रीमान् सूर्य हेब्बार् शुभा भगिनी सायन्त इत्यादिभ्यः अपि धन्यवादाः नृत्यनिर्देशनं कृतवत्यौ निश्चिता भगिनी ममता भगिनी च एताभ्याम् अपि धन्यवादाः दीपध्वनि वेदिकालङ्कार इत्यादि सर्वविधव्यवस्थां कल्पितवते जगदीशमहोदयः तथा तस्य सहायकेभ्यः अपि धन्यवादाः मधुरव्यवस्थां कृतवते हेब्बार् कोण्डिमेण्ट्स् कृते अपि धन्यवादाः बालकेन्द्रे बालान् प्रेषयित्वा बालेषु संस्कृतरुचिम् उत्पादितवन्तः पोषकाः तेभ्यः अपि धन्यवादाः शान्तिमन्त्रम् उक्त्वा गच्छामः कृपया उपविशन्तु एकपङ्क्तिम् अहं वदामि सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः